सुदर्शन षट्कम्। सहस्रादित्यसङ्काशम् सहस्रवदनं प्रभुम् सहस्रदं सहस्रारम् प्रपद्येऽहं सुदर्शनम्। हसन्तं हारकेयूर मुकुटाङ्गदभूषणम् भूषणैर्भूषितातनुम् प्रपद्येऽहं सुदर्शनम्। स्राकारसहितं मन्त्रम् पठन्तं शत्रुनिग्रहम् सर्वरोगप्रशमनम् प्रपद्येऽहं सुदर्शनम्। रणत्किङ्किणीजालेन राक्षसघ्नं महाद्भुतम् व्याप्ताकेशं विरूपाक्षम् प्रपद्येऽहं सुदर्शनम्। हुङ्कार भैरवं भीमं प्रणतार्तिहरं प्रभुम् सर्वपापप्रशमनम् प्रपद्येऽहं सुदर्शनम्। फट्कारान्तमनिर्देश्यम् महामन्त्रेण संयुतम् शुभं प्रसन्नवदनम् प्रपद्येऽहं सुदर्शनम्। एतैः षड्भिः स्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोति सर्वात्मा सर्वत्र विजयी भवेत् इति श्रीसुदर्शन षट्कं सम्पूर्णम्।